नमः। ॐ पञ्चमुखी हनुमते नमः। पञ्चवक्त्रम् महाभीमन् त्रिनेत्रम् च महाबलम् सिंहिकागर्भसम्भूतम् हनुमन्तम् नमाम्यहम्। ॐ हं हनुमते रक्ष रक्ष सर्वतो माम्। ॐ हं हनुमते रक्ष रक्ष सर्वतो माम्। पूर्वे हनुमान् कपिमुखधारी रक्षतु माम्। दक्षिणे नारसिंहवापुर्माम् सदा पातु। पश्चिमे गरुडरूपवान् रक्षतु। उत्तरदिशि वराहरूपः सदा रक्षतु माम्। पूर्वे हयग्रीव विग्रह पातु मे शिरः। अधस्तात् ब्रह्मास्त्ररूपः पातु पादयुग्मम् सदा मम। अष्टदिशि रक्षतु पञ्चवक्त्रः। स्वप्ने जागृति गच्छतः पश्यतः शयानम्। पश्यन्तम्